मोहादारभ्यते कर्म यत्तत्तामसमुच्यते मुक्तसङ्गो नहं वादी विद्युत्साहसमन्वितः सिद्ध्यो निर्विकारः कर्ता सात्विक उच्यते रागी कर्म फलप्रेक्षु लुब्धो हिंसात्मको शुचिः शोकान्वितः कर्ता राजसः परिकीर्तितः अयुक्तः प्राकृतस्तब्धः नैष्कृतिकोलसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धिर्भेदं धृतिश्चैव गुणास्त्रिविधं शृणु प्रोच्यमानमशेषेण निरङ्गेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वित्ति बुद्धि सा पार्थ सात्विकी यया धर्ममधर्मं च कार्यं च कार्यमेव च आयथावत् प्रजानाति बुद्धि सा पार्थ राजसी अधर्मं धर्ममिति मन्यते तमसा वृतां सर्वार्थान् विपरीतांश्च बुद्धिः सा पार्थ तामसी विद्या यया धारयते मनः प्राणेन्द्रियक्रियाः योगेनाव्यभिचारिण्या धृतिः सा पार्थ सात्विकी यया तु धर्मकामार्थान् धृत्या धारयतेऽर्जुन प्रसङ्गेन फलाकाङ्क्षी धृतिः सा पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुच्यते दुर्मेधा धृतिः सा पार्थ तामसी सुखमिदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासाद्रमते यत्र दुःखं तञ्च निगच्छति यत्तदग्रे विषमिव परिणामे मृतोपमं तत्सुखं सात्विकं प्रोक्तम्